ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ನಾವು ತ್ರಿಮೂರ್ತಿ ರೂಪ ಗುರುಗಳ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರದ ಹೆಸರು ಘೋರ ಕಷ್ಟೋದ್ಧರಣ ಮಂತ್ರ ಅಂತ. ಹೆಸರಲ್ಲೇ ಇರುವ ಹಾಗೆ ಈ ಮಂತ್ರ ಘೋರ ಕಷ್ಟಗಳಿಂದ ಪಾರು ಮಾಡ್ತದೆ. ಜೊತೆಗೆ ಪಾಪ, ವ್ಯಾಧಿ, ಭಯ ಹಾಗೂ ಕ್ಲೇಶವನ್ನು ಅಂದ್ರೆ ಜಗಳಗಳನ್ನು ಹರಣ ಅಂದ್ರೆ ನಾಶ ಮಾಡ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ ಗುರುಗಳಿಗೆ ದತ್ತಾತ್ರೇಯ ಅನ್ನುವ ಹೆಸರು ಹೇಗೆ ಬಂತು ಅಂತ ತಿಳ್ಕೊಳ್ವ. ತ್ರಿಮೂರ್ತಿಗಳಾದ ಬ್ರಹ್ಮ, ವಿಷ್ಣು ಹಾಗೂ ಮಹೇಶ್ವರ ದೇವರು ತಮ್ಮನ್ನು ತಾವು ಅತ್ರಿ ಮಹರ್ಷಿಗಳಿಗೆ ಮತ್ತು ಮಾತೆ ಅನಸೂಯ ಅವರಿಗೆ ಮಗನಾಗಿ ಕೊಟ್ರು. ಹಾಗಾಗಿ ಗುರುಗಳನ್ನು ತ್ರಿಮೂರ್ತಿ ರೂಪ ಅಂತ ಕರೀತಾರೆ. ದತ್ತಾತ್ರೇಯ ಹೆಸರು ಎರಡು ಪದಗಳಿಂದ ಆಗಿದೆ, ದತ್ತ ಮತ್ತು ಅತ್ರೇಯ. ದತ್ತ ಅಂದ್ರೆ ಕೊಡಲ್ಪಡುವುದು, ಅಂದ್ರೆ ತ್ರಿಮೂರ್ತಿಗಳು ಕೊಟ್ಟಿರುವ ಮಗು, ಮತ್ತು ಗುರುಗಳು ಅತ್ರಿ ಮಹರ್ಷಿಗಳ ಪುತ್ರರಾದದ್ರಿಂದ ಅತ್ರೇಯ ಅನ್ನುವ ಹೆಸರು ಬಂತು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ನರಸಿಂಹದೇವರು ಎಲ್ಲಿಂದ ಪ್ರತ್ಯಕ್ಷರಾದರು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕಂಬದಿಂದ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು SPC create shorts. ಸದಾ ಭಕ್ತಿ ಮಾಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ತ್ರಿಮೂರ್ತಿ ರೂಪ ಗುರುಗಳ ಎರಡನೇ ಅವತಾರ ಯಾರು? A. Shri Narasimha Saraswati Swami, B. Shripada Shrivallabha, C. Gajanana ಮಹಾರಾಜರು, ಡಿ. ಸ್ವಾಮಿ ಸಮರ್ಥರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ತ್ರಿಮೂರ್ತಿ ರೂಪ ಗುರುಗಳ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ತ್ರಿಮೂರ್ತಿ ರೂಪಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಪಾಪಂ ತಾಪಂ ವ್ಯಾಧಿಮಾಧಿಂ ಚ ದೈನ್ಯಂ ಭೀತಿಂ ಕ್ಲೇಶಂ ತ್ವಂ ಹರಾಶು ತ್ವದನ್ಯಂ ತ್ರಾತಾರಂ ನೋ ವೀಕ್ಷ ಈಶಾಸ್ತಜೂರ್ತೆ ಘೋರಾತ್ ಕಷ್ಟಾದುದ್ಧರಾಸ್ಮಾ ನಮಸ್ತೆ. ಪಾಪಂ ತಾಪಂ ವ್ಯಾಧಿಮಾಧಿಂ ಚ ದೈನ್ಯಂ ಭೀತಿಂ ಕ್ಲೇಶಂ ತ್ವಂ ಹರಾಶು ತ್ವದನ್ಯಂ ತ್ರಾತಾರಂ ನೋ ವೀಕ್ಷ ಈಶಾಸ್ತಜೂರ್ತೆ ಘೋರಾತ್ ಕಷ್ಟಾದುದ್ಧರಾಸ್ಮಾ ನಮಸ್ತೆ. ಪಾಪಂ ತಾಪಂ ವ್ಯಾಧಿಮಾಧಿಂ ಚ ದೈನ್ಯಂ ಭೀತಿಂ ಕ್ಲೇಶಂ ತ್ವಂ ಹರಾಶು ತ್ವದನ್ಯಂ ತ್ರಾತಾರಂ ನೋ ವೀಕ್ಷ ಈಶಾಸ್ತಜೂರ್ತೆ ಘೋರಾತ್ ಕಷ್ಟಾದುದ್ಧರಾಸ್ಮಾ ನಮಸ್ತೆ. ಪಾಪಂ ತಾಪಂ ವ್ಯಾಧಿಮಾಧಿಂ ಚ ದೈನ್ಯಂ ಭೀತಿಂ ಕ್ಲೇಶಂ ತ್ವಂ ಹರಾಶು ತ್ವದನ್ಯಂ ತ್ರಾತಾರಂ ನೋ ವೀಕ್ಷ ಈಶಾಸ್ತಜೂರ್ತೆ ಘೋರಾತ್ ಕಷ್ಟಾದುದ್ಧರಾಸ್ಮಾ ನಮಸ್ತೆ. ಪಾಪಂ ತಾಪಂ ವ್ಯಾಧಿಮಾಧಿಂ ಚ ದೈನ್ಯಂ ಭೀತಿಂ ಕ್ಲೇಶಂ ತ್ವಂ ಹರಾಶು ತ್ವದನ್ಯಂ ತ್ರಾತಾರಂ ನೋ ವೀಕ್ಷ ಈಶಾಸ್ತಜೂರ್ತೆ ಘೋರಾತ್ ಕಷ್ಟಾದುದ್ಧರಾಸ್ಮಾ ನಮಸ್ತೆ. ಪಾಪಂ ತಾಪಂ ವ್ಯಾಧಿಮಾಧಿಂ ಚ ದೈನ್ಯಂ ಭೀತಿಂ ಕ್ಲೇಶಂ ತ್ವಂ ಹರಾಶು ತ್ವದನ್ಯಂ ತ್ರಾತಾರಂ ನೋ ವೀಕ್ಷ ಈಶಾಸ್ತಜೂರ್ತೆ ಘೋರಾತ್ ಕಷ್ಟಾದುದ್ಧರಾಸ್ಮಾ ನಮಸ್ತೆ. ಪಾಪಂ ತಾಪಂ ವ್ಯಾಧಿಮಾಧಿಂ ಚ ದೈನ್ಯಂ ಭೀತಿಂ ಕ್ಲೇಶಂ ತ್ವಂ ಹರಾಶು ತ್ವದನ್ಯಂ ತ್ರಾತಾರಂ ನೋ ವೀಕ್ಷ ಈಶಾಸ್ತಜೂರ್ತೆ ಘೋರಾತ್ ಕಷ್ಟಾದುದ್ಧರಾಸ್ಮಾ ನಮಸ್ತೆ. ಪಾಪಂ ತಾಪಂ ವ್ಯಾಧಿಮಾಧಿಂ ಚ ದೈನ್ಯಂ ಭೀತಿಂ ಕ್ಲೇಶಂ ತ್ವಂ ಹರಾಶು ತ್ವದನ್ಯಂ ತ್ರಾತಾರಂ ನೋ ವೀಕ್ಷ ಈಶಾಸ್ತಜೂರ್ತೆ ಘೋರಾತ್ ಕಷ್ಟಾದುದ್ಧರಾಸ್ಮಾ ನಮಸ್ತೆ. ಪಾಪಂ ತಾಪಂ ವ್ಯಾಧಿಮಾಧಿಂ ಚ ದೈನ್ಯಂ ಭೀತಿಂ ಕ್ಲೇಶಂ ತ್ವಂ ಹರಾಶು ತ್ವದನ್ಯಂ ತ್ರಾತಾರಂ ನೋ ವೀಕ್ಷ ಈಶಾಸ್ತಜೂರ್ತೆ ಘೋರಾತ್ ಕಷ್ಟಾದುದ್ಧರಾಸ್ಮಾ ನಮಸ್ತೆ. पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते। घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं। भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्षयीशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते। ಧನ್ಯವಾದಗಳು.